ॐ श्री जगदम्बार्पणमस्तु। अथ सप्तशती प्रथमचरित्रं प्रथमोऽध्यायः मधुकैटपवधः। ॐ नमश्चण्डिकायै। ॐ अथ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दा शक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपं। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रे जपे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघाञ्चूलं भुशुण्डीं शिरः, शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां। यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐ मार्कण्डेय उवाच। सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तद्वुत्पत्तिं विस्तराद्गदतो मम, महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः, स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः। सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान्, बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तथा। तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः, न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जितः। ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तथा प्रबलारिभिः, अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः। कोशो बलं चापहृतं तत्रापि स्वपुरे ततः, ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गगनं वनम्। स तत्राश्रममद्राक्षीद्विजवर्यस्य मेधसः, प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं। तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः, इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे। सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा। न जाने स प्रधानो मे शूरहस्ती सदा मदः, मम वैरिवशं यातः कान् भोगान् उपलप्स्यते। ये ममानुगता नित्यं प्रसादधनभोजनैः, अनुवृत्तिं ध्रुवं तेभ्यः कुर्वन्त्यन्यमहीभृताम्, असंयग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं। सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यम् एकं ददर्श सः, स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रगः। सशोक इव कस्मात्त्वं दुर्मना इव लक्ष्यसे, इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं। प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपम्। वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले
पुत्रधारैर्निरस्तश्च धनलोभाधसाधुभिः विहीनस्वजनैर्दारैः पुत्रैराधाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च धाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसं वैश्य उवाच एवम् एतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वापि बन्धुषु तेषां कृते मे निःश्वासो धैर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथान्यायं यथार्हं तेन संविधम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्यपार्थिवौ राजोवाच बहवं स्वामहं प्रष्टुम् इच्छाम् एकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तः तेषु हार्दि तथाप्यति एवम् एव तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्दस्य मूढताम् ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषये गोचरे विषयाश्च महाभागयाति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद्राद्रावन्दास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततो भयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् जावचञ्चुषु घनमोक्षाद्धृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत्
ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजम् यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यथा उत्पन्नेति तथा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जहत्येकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विज्ञातै मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तां एकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी विजनी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिः तथा तुष्टिः त्वं शान्तिर्क्षान्तिर्येव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी भाणा भुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वागिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत् सृष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णु शरीरग्रहणमहं ईशान एव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत्
सा त्वमित्तं प्रभावै स्वैरुधारैर्देवि संस्तुता मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्ताय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तथा मुक्तो जनार्दनः एकार्णवे शयनात् ततः सत्तदृशे च तौ मधुकैटभौ धुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्तेक्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियताम् इति केशवं श्रीभगवान् उवाच भवेत्तामध्यमे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्याम् इति तथा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जगिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ये जगने शिरसि तयोः एवम् एषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवदो नाम प्रथमोऽध्यायः। ॐ श्री जगदम्बार्पणमस्तु।